भगवती स्वतन्नस्य गायन करतो शीतल महोदयां निवेदयामि। वाचन ग्रहण कर्तुं विनम्य इति एतत् कार्यक्रमस्य अतिथिरूपे प्राप्तवान् महोदयान् स्वागतापि कर्तव्यमस्ति। अतः श्री माननीय महेन्द्र महोदयस्य स्वागत कर्तुम् अत्र अनिल महोदयं निवेदयामि। अध्याय अष्टाध्यायी गीतायाम् 18 अध्याय 17 श्लोकाः सन्ति। गीताया गणना प्रस्थानत्रये भवति, यस्मिन् उपनिषत् ब्रह्मसूत्र च अपि सम्मिलित अस्ति। अत एव भारतीयपरम्परानुसार गीताया स्थानम् अपि यः उपनिषत् धर्मसूत्र च अस्ति तदेव अस्ति। मुख्य विषय विद्वानो गीताया प्रतिपाद्य विषय ज्ञान योग कर्म योग भक्ति योग च मन्यते। व्यावहारिक रूपेण गीताया प्रबंधन, मनोविज्ञान, समाजशास्त्र, राजनीतिशास्त्र, मानव आचार संहिता आदि ज्ञान विज्ञानस्य अनेकानि लोकोपयोगी विषयस्य वर्णानि सन्ति। वस्तुतः गीता वेद वेदांग उपनिषद दर्शन विभिन्न विचारा विभिन्न सिद्धान्तस्य विशालः कोशः अस्ति। भगवद्गीताया मानवाय जीवन दर्शन यच्छति। एकं लोकोक्ति प्रसिद्ध अस्ति, यादृशे यस्य दर्शन तादृशे तस्य जीवन। संरचना अथर्ववेदः विंशतिः काण्डानि सन्ति। अथर्ववेदः 30 सूत्राणि सन्ति। अथर्ववेदः 6,000 मन्त्राः सन्ति। मुख्यविषयः अथर्ववेदस्य मुख्यविषयः दैनन्दिनं जीवनस्य विविधाः समस्याः, रोगनिवारणं, शुभाशुभविधायकमन्त्राः, तत्त्वज्ञानं, दार्शनिकप्रश्नाः च। अस्मिन् वेदे वास्तुशास्त्रम्, आयुर्वेदः, सामाजिकविषयकाः मन्त्राः च विस्तरेण विवृताः सन्ति। अथर्ववेदे विशेषेण गृहसूत्राणि, आचार्यसूत्राणि च अन्तर्भाष्यन्ते। अथर्ववेदस्य सम्पूर्णनाम अथर्वाङ्गिरस् इति अस्ति। यत्ने ब्रह्मा नाम पृथ्वीज एतस्य विनियोगः करोति, अतः अस्य ब्रह्मदेव इति अपि नाम अस्ति। अथर्वाङ्गिरश्च द्वौ वैदिक ऋषिं मन्त्रस्य ज्ञानं भवति। अथर्व ऋषिं रोगनिवारणं मन्त्रस्य ज्ञानं भवति, तथा अंगिरस् ऋषिं शत्रुत्वनाशस्य मन्त्रस्य ज्ञानं भवति। अथर्ववेदः विविधानां विषयाणां संकलनम् अस्ति। अस्मिन् एव वेदे विविधाः औपचारिकमन्त्राः, वशीकरणमन्त्राः, आरोग्यस्य मन्त्राः च सन्ति। अस्मिन् एव वेदे धर्मः, अर्थः, कामः, मोक्षः च विषये विवेचनानि सन्ति। धन्यवादः। अस्मिन्नेव वेदे यज्ञकर्माणां क्रमविधिश्च उपवेदाः सन्ति। तस्मिन्नेव यज्ञविधि यज्ञकर्मचारिणां च विस्तरेण च विस्तृताः सन्ति। अद्य अहं ऋग्वेदविषयं कथयामि। ऋग्वेदः प्राचीनवेदः अस्ति। अस्मिन् विविधेभ्यः देवतेभ्यः मन्त्राः सन्ति।
यथा अग्नि इंद्र वरुण उपसः आदित्य सविता मरुतः इत्यादि अस्य वेदस्य उपनिषदा ऋग्वेदस्य सूक्तानि विभाजनस्य कार्य शुक्लः कुर्वन्ति। धन्यवादः।